प्रणमामि आचार्य, सुप्रभातम्। सुप्रभातम्। कुर्मः। ॐ विश्वं देव सवितुर्वरेण्यं भर्गो यद्भद्रं तन्नासो वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिं सूत्रकारं च प्रणतोऽस्मि प्रवीं श्रौत्रारहन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टुय्यमानोऽप्यगुणो विजयतेतराम् पूर्वार्धे कथितास्तु प्रपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायोचराः। नमः पाणिनिपात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमःभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र आम्, 80तमः पाठः गतपाठः प्रवृत्तः अभूत्। अत्र सर्वादौ वयं सूत्रं पठितवन्तः, तत् ओदितश्च इति। नाम यः धातुः ओदित भवति, ओत् इति यस्य सः, तस्मात् परतः विहितस्य क्तप्रत्ययस्य तकारस्य नकारादेशः भवति, अतः भुग्नः इति रूपं तत्र भवति इति तत्र वयं पठितवन्तः। तदनन्तरं दूनः अन्यानि अपि रूपाणि साधितानि। गृहीणः स्वादयः ओदितः इति गणे उक्तम्, अतः सूनः सूनवान् इत्यपि भवति, दूनः दूनवान् इत्यपि भवति। ओदिदन् मध्ये डीङः पाठसामर्थ्यान् नेट् उड्डीनः इट् भवति इति। यद्यपि डी धातुः तत्र सेडेव अस्ति, तथापि इट् न भवति इति तत्र उक्तम्। इति एतत् सूत्रम् अस्माभिः पठितमासीत्। एवञ्च एषः 80तमः पाठः प्रवृत्तः। इदानीम् 81तमः पाठः अस्माकं क्रमे अग्रे आरब्धः भवति। अग्रिमं सूत्रं पठामः मन्यः। एकनिमेषः आगच्छामि, निमेषमेव। हृदयः। अस्तु, अग्रिमं सूत्रं पठामः। सूत्रं वर्तते, श्रूयते खलु मान्यः? सम्यक् श्रूयते महोदय। अस्तु, सूत्रमग्रिमं वर्तते द्रवमूर्तिस्पर्शयोः स्यः इति। अत्र सूत्रस्य पदपरिचयः प्राप्तव्यः। द्रवमूर्तिस्पर्शयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। स्यः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। द्रवस्य मूर्तिः द्रवमूर्तिः, द्रवमूर्तिश्च स्पर्शश्च द्रवमूर्तिस्पर्शौ, तयोः द्रवमूर्तिस्पर्शयोः एवं विग्रहः करणीयः। तत्पुरुषगर्भः इतरेतरयोगद्वन्द्वः। षष्ठी तत्पुरुष
गर्भ इतरेतरयोगद्वन्द्वः। प्रकृते महोदय तत्र समासः पुनः वदतु वा? द्रवस्य मूर्तिश्च द्रवमूर् द्रवस्य मूर्तिः, द्रवस्य मूर्तिः द्रवमूर्तिः षष्ठी तत्पुरुषः। अस्तु। द्रवमूर्तिश्च स्पर्शश्च, द्रवमूर्तिस्पर्शौ, Mhm. तयोः द्रवमूर्तिस्पर्शयोः एवं इतरेतर द्वन्द्वः अस्तु। षष्ठी तत्पुरुषगर्भेतरेतरयोगद्वन्द्वः। अस्तु अस्तु। इतरेतरयोगद्वन्द्वस्य गर्भे षष्ठी तत्पुरुषः वर्तते इति भावः। तर्हि विपरीततया लेखनीयं किल? तत्पुरुषगर्भ इतरेतरद्वन्द्वः लेखनीयम्, इतरेतरद्वन्द्वगर्भ तत्पुरुषः इति लेखनीयं वा? नाम तर्हि तद् विग्रहभेदः भेदेन कथमपि शक्यते। षष्ठी तत्पुरुषः गर्भे अस्ति। न, इतरेतरद्वन्द्वगर्भे तत्पुरुषः अस्ति किल? इतरेतरयोगद्वन्द्वस्य गर्भे तत्पुरुषः षष्ठी तत्पुरुषः अस्ति। ओ एवं वा, अस्तु। षष्ठी त- तत्पुरुषः गर्भः यस्य इतरेतरयोगद्वन्द्वस्य सः ओ, षष्ठी तत्पुरुषगर्भः इति बहुव्रीहि समासः। षष्ठी तत्पुरुषगर्भश्चासौ इतरेतरयोगद्वन्द्वश्च इति पुनः कर्मधारय। अतः यत्पदं मया प्रयुज्यमानं वर्तते षष्ठी तत्पुरुषगर्भ इतरेतरयोगद्वन्द्वः, षष्ठी तत्पुरुषगर्भेतरेतरयोगद्वन्द्वः इति यत् मया समस्तपदं प्रयुक्तं एतत् समस्तपदं पुनः बहुव्रीहि गर्भकर्मधारयः भवति। अवगम्यते वा, भ्रमाय जातं वा? ईषत् शृणोमि महोदय, पुनः श्रोष्यामि, अग्रे किमपि गच्छतु। नास्ति नाम श- अत्र द्वन्द्वः अस्ति सम्यक्। कुत्र? हा, सत्यं। द्रवमूर्तिस्पर्शयो हम्म, स्पर्शयो इति पदे द्वन्द्वः अस्ति। एषः द्वन्द्वः कीदृशः? एषः द्वन्द्वः षष्ठितत्पुरुषगर्भः अस्ति। तत्र सत्यं। विग्रहः कथं? षष्ठितत्पुरुषः गर्भे यस्य हम्म। सः षष्ठितत्पुरुषगर्भः ततः तत्पुरुष कर्मधारय। गर्भे यस्य इति नास्ति षष्ठे तत्पुरुषः गर्भः यस्य इति भवति एवमपि किल? भवितुमर्हति, एवमपि शक्यते, अस्तु। हम्म, एवमपि शक्यते। अस्तु। एवं विग्रहः। अस्तु महोदय। अत्र स्फाय स्फीनिष्ठायाम् इत्यतः निष्ठायाम् इत्यनुवर्तते। शनः सम्प्रसारणं पुत्रपत्योस्तत्पुरुष इत्यतः सम्प्रसारणम् इत्यनुवर्तते। षाष्ठमिदं सूत्रं वर्तते परन्तु कृत्सम्बन्धं वर्तते, अतः अत्र पठितम्। आ, द्रवस्य मूर्तौ काठिन्ये स्पर्शे चार्थे। तत्र कस्यचन द्रवस्य मूर्तिः भवेत्, सा मूर्तिः कठिनतां प्राप्तवती स्यात्। तस्याः मूर्तौ काठिन्ये सति, काठिन्यं नाम को अर्थः? कठोरः, हार्ड् इति यदा आङ्ग्लेन वदामः वयं। यथा जलं द्रवीभूतं भवति, पाषाणः कठिनः भवति अथवा कठोरः भवति। कठिन इत्यस्य शब्दस्य प्रयोगः अस्माभिः अर्थान्तरे अपि क्रियते। टफ्, क्लिष्टम्, एषः विषयः तु कठिनः अस्ति। कोऽर्थः? नाम सामान्यतया बुद्धौ न प्रविशति, तथा कठोरः विषयः अस्ति एषः। यद्यपि तत्र विषयः स्थूलभूतः न भवति, परन्तु तत्रापि प्रयोगः भवति। वस्तुतः अर्थः कठिनस्य भावः काठिन्यं, कोऽर्थः नाम कठोरता, हार्ड्नेस् इति। तर्हि द्रवस्य तद् उदाहरणे इतोपि स्पष्टः एष विषयः भविष्यति। द्रवस्य मूर्तौ काठिन्ये, हा?
द्रवस्य या मूर्तिः वर्तते तस्याः काठिन्ये गम्यमाने एकः अर्थः। द्वितीयः अर्थः स्पर्शे चार्थे, स्पर्शार्थे च गम्यमाने श्यैः सम्प्रसारणं स्यात्। तत्र श्यैः इति कश्चन धातुः, तस्य सम्प्रसारणं भवति इति उच्यते। गत्यर्थकः सः धातुः श्यैः गतौ। कदा? निष्ठाया। निष्ठा च का भवति? तत्प्रत्ययः तवतु प्रत्ययश्च, एतत् प्रत्ययद्वयं निष्ठा इत्युच्यते। आ, तर्हि अग्रे उदाहरणम् अस्माभिः साधयिष्यते। श्योस्पर्शे इत्यत्र अस्मिन् सूत्रे उदाहरणं नास्ति वा महोदय? तद् नास्ति, तस्य उदाहरणमेतदेव भवति यद् अग्रिमसूत्रस्य अस्ति। शीनं घृतं, शीनम् एतत् ओके साधनं शीनं। तर्हि तत्र श्यै इति धातुः स्वीक्रियते। ततः निष्ठा अनेन सूत्रेण क्तप्रत्ययः क्रियते। श्यैः नकारः इत् श्यै ता इति स्थिते। आदेश उपदेशेश इत्यनेन सूत्रेण धातोः ऐकारस्य आकारादेशः भवति श्या त। ततः द्रवमूर्तिस्पर्श्यो स्यः, अनयोः अर्थयोः यदा विवक्षा भवति तदा धातोः यः यकारः अस्ति तस्य स्थाने सम्प्रसारणम् इकारः आगच्छति। का स्थितिः जाता? श इ आ त। सम्प्रसारणाच्च इत्यनेन पूर्वरूपम् इ आ, अनयोः इ इत्येव रूपं भवति पूर्वस्य। शि ता इति जातम्। ततः अत्र अन्यत् कार्यं करणीयं, नाम एतेन सूत्रेण तु यत् करणीयं तत् कृतं। किं? द्रवमूर्तिस्पर्शः। इदानीमत्र निष्ठातकारस्य नकारादेशविधानाय अग्रिमं सूत्रं वर्तते अष्टमाध्यायस्य। एवं सम्बन्धः भवति सूत्रेषु। तर्हि सूत्रमस्ति श्योस्पर्शे इति अग्रिमं सूत्रम्। काठिन्यार्थः स्पर्शार्थश्च, एतद्वयमपि उदाहरणस्य पूर्णतया सिद्धौ स्पष्टः भविष्यति विषयः। हा, शोस्पर्शे इति किं कथयति? श्यः अस्पर्शे एवं विग्रहः। श्यः इति पञ्चम्यन्तम्, अस्पर्शे इति सप्तम्यन्तं। न स्पर्शः अस्पर्शः, तस्मिन् अस्पर्शे न तत्पुरुषः। पदाभ्यां निष्ठातो नः पूर्वस्य जलः इत्यतः निष्ठातः अनः इति अनुवर्तते। सूत्रस्य अर्थः कः? श्यैङः, नाम श्यैङ इति यः धातुः अस्ति, निष्ठातस्य नाम निष्ठातकारस्य नः स्यात्, नकारादेशः भवति अस्पर्शे अर्थे, यदा स्पर्शार्थः न विवक्षितः भवति। सम्यक्। गतेन सूत्रेण, यत् सूत्रमधुनैव अस्माभिः पठितं, द्रवमूर्तिस्पर्शस्यः इत्यनेन अस्माभिः द्रवमूर्त्यर्थे गम्यमाने सम्प्रसारणं कृतमस्ति, तदपि बुद्धौ स्थापनीयम्। अतः स्पर्शार्थविवक्षा नास्ति सद्यः। एतेन च सूत्रेण, प्रकृते यत् सूत्रं, तेन सूत्रेण अस्पर्शार्थे गम्यमाने तकारस्य नकारादेशः क्रियते। अतः शि त, तकारस्य नकारादेशः शि न, ततः हलः इति दीर्घः इति कथ्यते। शी न, शीन विभक्तिकार्यं कुर्मश्चेत् शीनं घृतम् इति रूपं तत्र सिद्धं भवति। हम्म। अर्थः कः महोदय? तदेव शीनं कृतं। शीनं घृतं। इदानीं घृतस्य अवस्था द्वयं भवति। हम्म। घृतं यदा उष्णम् उष्णतां प्राप्नोति तथा तत् तरलं भवति, द्रवभूतः सः पदार्थः भवति। क्षणं। घृतनिर्माणं यदा कुर्मः, क्षीरं, क्षीरात् दधिः, दध्नः,
नवनीतं नवनीतात् घृतम्। तदा तस्य तरलावस्था भवति। यदि तत् शीतावस्थां प्राप्नोति, नाम शैत्यं प्राप्नोति, रेफ्रिजिरेटर् मध्ये, फ्रिड्ज् मध्ये वा, तदा तस्य द्रवस्य मूर्तिः जायते। अत एव तत्र सूत्रार्थे किमुक्तं, द्रवस्य मूर्तौ इस् इक्वल् टु काठिन्ये, मूर्तौ अर्थात् काठिन्ये, नाम द्रवस्य यदा मूर्तिः नाम कठिनता, कठोरावस्था जाता भवति तदा। तर्हि एतत् सम्प्रसारणं तदा एव यदा कश्चन तरलपदार्थः कठोरतां प्राप्तवान् भवति। अत्र अस्माकं हिमाचलेषु तु सर्वदा शीनं घृतमेव भवति। यदा स्थापयामः, निर्माणानन्तरं पात्रे स्थापयामः, तत् नाम शैत्यं भवति, अतः शीनं भवति आधिक्येन। आतपे स्थापितः चेत् भिन्नः विषयः, तदा द्रवावस्थां प्राप्नोति, अन्यथा शीनमेव भवति। तद् कठोरता भवति। कठोरता खा भवति। हा, अस्तु अस्तु। तद् आचार्य, भोजनाय क्षीणं जलमपि वक्तुं शक्यते वा? भवितुमर्हति, भवितुमर्हति। यतोहि अस्तु। यदि अत्र वयं शीतकाले किं भवति, अत्र अस्माकं रात्रौ बकेट् आम् आम्। किमपि बहिः स्थापितमस्ति, जलस्य पूर्णं बकेट्, द्रोणी, जलापूरिता द्रोणी यदि बहिः स्थापिता अस्ति तर्हि प्रातः यावत् सा द्रोणीः हिमखण्डभूता जायते रात्रौ तथा। कठोरता प्राप्नोति। आमाम्, अतः क्षीणं जलं नाम तत् हिमत्वं प्राप्तम् अस्ति तेन, पूर्वं द्रवम् आसीत्, एवं घृतम् अपि भवत्येव। कानिचन अन्यानि अपि, कानिचन तैलानि, कोकोनट् आयिल् तथैव भवति, क्षीणं नारिकेलतैलम् इत्यपि प्रयोगः भवितुमर्हति। एवमेव अन्यान्यपदार्थाः तेपि भवितुमर्हन्ति। दुग्धं यदि कृतम् ऐस्क्रीम् रूपेण कन्वर्ट् कृतं तर्हि क्षीणं दुग्धम् इत्यपि भवितुमर्हति, परन्तु प्रसिद्धः व्यवहारः क्षीणं घृतम् इति अस्ति। अतः अत्र पर्वतेषु तु क्षीणं घृतमेव अन्तः भवति, तत् द्रवं करणीयं भवति भक्षणाय अस्तु अथवा सेवनाय। एवमस्ति मान्यः, विशिष्टः एषः प्रयोगः। ततः स्पर्शार्थे गम्यमाने एव, हा न न आ, भवता यथा पृष्टं खलु शीनं जलम्। तदपि उदाहरणमस्ति मूले हा, तत् प्रत्युदाहरणमस्ति, नाम अस्पर्शे किं, अप्रत्युता हा। नाम स्योस्पर्शे इत्यनेन तकारस्य नकारादेशः कृतः खलु, अस्पर्शार्थे गम्यमाने। हम्म। सम्यक् सम्यक् सम्यक्। क्षीणं जलम् इत्यपि भवति, उदाहरणं भवति यदा तत्र जलं कठोरा काठिन्यावस्थां, मूर्त्यवस्थां प्राप्तवत् भवति, तदा यद् जलं विना कठोरावस्थाम् अपि शीतं भवति खलु, सत्यं। तदा तस्य वयं स्पृष्ट्वा जानीमः। शैत्यस्य उष्णस्य च गुणः कथं ज्ञायते, स्पर्शेन ज्ञायते। स्पर्शाधीनः शीतानुभवः, स्पर्शाधीनः उष्णानुभवः भवति। जलस्य वस्तुतः मूलतः स्वभावः शीतस्वभावः एव भवति, तेजसः संयोगेन तत् उष्णतां प्राप्नोति इति पदार्थशास्त्रे, पदार्थविवेचनशास्त्रे पठामः वयम्, अर्थात् तर्कशास्त्रे भवतु। तर्हि नाम सामान्यतया शीतलं जलं शीतलं अत्रापि तथा शीतं जलं भवति, अथवा तच्छैत्यं भवतां रेफ्रिजिरेटर् मध्ये अपि अनुभवितुं शक्नुवन्ति। शीतकाले अत्र शीतं जलं हस्तेन स्प्रष्टुं न शक्नुमः, तथा स्थितिः भवति। स्पृष्टं चेत् 5 निमेषान् यावत् अङ्गुलिः कुत्रचित् हीटर् पुरतः प्रतापनीयः, हस्तः प्रतापनीयः भवति, तदा तत्र रक्तसञ्चारः जायते, अन्यथा जाम् भवति। अतः अथवा सामान्यशीतं वा जलं स्पर्शेन जानीमः वयम्,
अतः तत्र स्पर्शार्थप्रसङ्गः भवति। स्पर्शेन तस्य शैत्यं जायते। अतः स्पर्शार्थगम्यमाने तु स्योस्पर्शे शः असपर्शे अस्पर्शे इत्यस्य प्रवृत्तिः न भवति, तत्र तकारस्य नकारः न भवति। तर्हि शीतं जलमिति यदि प्रयोगः श्रुतः तर्हि जलं शीतम् अस्ति परन्तु द्रवीभूतमेव अस्ति, तेन मूर्त्यवस्था कठिनावस्था न प्राप्ता वर्तते इति भावः। यदि कठिनावस्था प्राप्ता वर्तते तर्हि तु क्षीणं जलमिति प्रयोगः भवत्येव, साधु एव। तत्र क्लेशः नास्ति, भवत्येव। एवं खलु? इदानीं आ, स्पष्टः खलु एतावान् विषयः मन्यः? इत्युक्ते जलस्य स्पर्शः आवश्यकः इति वदति वा भवान्? नाम किम् अन्यथा जलं शीतमस्ति इति कथं जानीमः? पुरतः जलं स्थापितमस्ति, अस्तु। उष्णं वा शीतं वा अस्ति, अनुमानेन ज्ञायेत किञ्चित्। इदं बाष्पम् उत्तिष्ठति जलात्, अतः उष्णं स्यात् इति। शीतकालः अस्ति अतः जलं शीतं स्यात् इति अनुमानेन ज्ञायेत। परन्तु सर्वात्मना नापि ज्ञायते। अनुमाने हेतुः कः? यदा तेन कदाचित् उष्णता स्पृष्ट नाम यदा केनचन अनुभवित्रा नाम अनुभवं करोति यः सः तेन यदा उष्णतायाः स्पर्शः कृतः अस्ति तदा एव उष्णता ज्ञायेत खलु। शैत्यस्य ज्ञानं तावता न भवितुमर्हति यदा यावत्पर्यन्तं तस्य स्पर्शः न कृतः स्यात्। अतः अत्र शीतं वा उष्णं वा इति स्पर्शाधीनम् अस्ति। एतद् गुणद्वयं स्पर्शाधीनं भवति। अतः स्पर्शप्रसङ्गः यत्रापि शीतम् अस्ति, शैत्यम् अस्ति, औष्ण्यम् अस्ति, गर्मी है, ठंड है, एतादृशप्रसङ्गः एते शब्दाः यदापि पुरतः आगताः तदा तत्र मूले स्पर्शः भवति, तस्य अनुभूतौ स्पर्शः भवति। अतः स्पर्शार्थः अत्र गम्यमानः अस्ति इति तत्र समन्वयनं करणीयं भवति, अवगन्तव्यम्। तर्हि घृतमपि तत् भवति न महोदय? घृतमपि भवति किल? न, घृतं तत्र तु भवति भवति परन्तु काठिन्यप्रसङ्गः तत्र अस्ति। शीतं जलम् इत्यत्र तु जलं शीतमेव अस्ति, कठिनतां न कठिनता यदि न प्राप्ता अस्ति तेन जलेन तदा तु शीतं जलमित्येव। यदि कठिनता प्राप्ता तदा क्षीणं जलमित्यपि भविष्यति। हा अस्तु, तदपि भवति किल? अस्तु। घृतं एकक्षणं भवत्या उक्तं घृतमपि तथा भवति। चिन्ता नास्ति, तत्र स्पर्शप्रसङ्गः नास्ति। क्षीणं घृतम् इत्यत्र स्पर्शचर्चा एव नास्ति तत्र। तत्र केवलं केनचन द्रवपदार्थेन कठिनावस्था यदि प्राप्ता वर्तते तदा तस्य कृते क्षीणं घृतमिति वक्तव्यं, तावदेव। अत्र कश्चन स्पर्शं कृत्वा तु नानुभवति खलु यत् एतत् कठोरं जातमस्ति भोः, तत्तु दृष्ट्वापि ज्ञायते। अथवा पश्यामि घृतं द्रवम् अस्ति वा न वा इति स्पर्शेनैव ज्ञायते, तथा वक्तुं न शक्यते खलु, तत्तु दृष्ट्वापि ज्ञायते। अतः स्पर्शप्रसङ्गः क्षीणं घृतं क्षीणं जलम् इत्यादिषु नास्ति इति भावः। उत्तमः अस्तु। प्रश्नः, परन्तु तत्र एवं समाधानं खलु। हम्म, अस्तु। परन्तु क्षीणं जलमपि भवितुम् अर्हति किल? तत्र तदेव नास्ति। यदि ऐस् रूपेण तत् परिवर्तितं। शीतं घृतमपि भवितुम् अर्हति किल? नास्ति वा? शीतं घृतं वस्तुतः यदि यदि द्रवावस्था घृतस्य अस्ति तर्हि निश्चयेन तत्र उष्णता भवति इति मम अनुभवः। भवतामपि स्यादेव, भवती अपि पाकशालायां कार्यं करोति एव, अनुभवं करोतु। यदि घृतस्य तरला द्रवावस्था अस्ति तर्हि शीतं तु कदापि न भविष्यति। तत् सामान्यं टेम्परेचर् वा भवेत्, किञ्चित् उष्णता तत्र भवत्येव कोकोनट् आयिल् मध्ये। यदा एव तेन किञ्चित् शैत्यं प्राप्यते तदा एव तस्य कठोरता आरभ्यते इति अनुभवसिद्धः विषयः इति चिन्तय, न वा? प्रायः न जानामि। अस्तु, अग्रे गच्छतु महोदय, न, चिन्ता मास्तु। भवती एक्स्पेरिमेण्ट् करोतु अद्य पाकशालायां। तत्र सामान्य टेम्परेचर् स्थापयतु, यावत्पर्यन्तं तत् क्षीणं न भवति घृतम् अथवा कोकोनट् आयिल् तावत्पर्यन्तं तत्र स्पृशतु, ज्ञास्यति।
एतत् शीततां न प्राप्तवत् अस्ति एतत् कोकोनट् आयिल् वा घृतं तथा ज्ञायेत। अस्तु। समीचीनम्। इदानीं गतं सूत्रं यत् पठितं शो स्पर्शे इत्यतः पूर्वं द्रवमूर्तिस्पर्शयोः इति, तत्र द्रवमूर्तिस्पर्शयोः इति किमर्थमुक्तम्? नाम द्रवस्य काठिन्यप्रसङ्गः वा स्यात्, स्पर्शप्रसङ्गः वा स्यात्, तदा एव तत्र सम्प्रसारणं भवति, अन्यथा न भवति। हम्म। तर्हि पश्यन्तु, संश्यानो वृश्चिकः इत्यस्ति। हम्म। तत्र प्रकृतप्रसङ्गे तत्र द्रवमूर्तिप्रसङ्गः नास्ति, नाम काठिन्यप्रसङ्गः नास्ति। अपि च स्पर्शार्थः अपि नास्ति प्रकृतौ उदाहरणे, अतः सम्प्रसारणमपि न भवति। संश्यानः वृश्चिकः, त्रिसमुत्तरपूर्वश्यै इति धातुः क्तप्रत्ययः भवति। शैः सम्प्रसारणतेन तकारस्य नकारोऽपि भवति। अतः तस्थाने न संश्यान इति प्रयोगः भवति। वृश्चिकः वृश्चिकः स्कार्पियो। संश्यान हा तत् किम् अस्ति संश्यानः अग्रे वृश्चिकः उच्यते, अर्थः उच्यते, शीतात् सङ्कुचितः इत्यर्थः। नाम शैत्यकारणात् तस्य सङ्कोचः अस्ति शरीरे। अतः प्रकृते द्रवमूर्तिप्रसङ्गः अपि नास्ति। वृश्चिकः द्रवः भवति वा? नास्ति। अतः तस्य, यद्यपि वृश्चिकः स्वयं कठिनः, यद्यपि तस्मिन् द्रवः अपि अस्ति, परन्तु अन्तः अस्ति तस्य विषं वा अन्यविधः रसः वा तच्छरीरस्थः कश्चन रसः वा, परन्तु वृश्चिकः स्वयं स्वभावतः द्रवभूतः नास्ति। तस्य तु शरीरं पृथ्वीमयम् अस्ति, पृथ्वी एव अस्ति। यथा अस्माकमपि शरीरं पृथ्वी भवति, स्थूलभागभूतः भूतं शरीरं। किञ्च यथा जलादीनां तरलपदार्थानां स्पर्शः सम्भवति, अतः स्पर्शप्रसङ्गः भवति, तद्वत् अत्र नास्ति। अतः प्रकृते सम्प्रसारणं न भवति, सामान्यतया एव प्रयोगः भवति इति भावः। एवं प्रत्युदाहरणप्रयोजनमस्ति मान्यः। न द्रवमूर्तिस्पर्शयोः अर्थयोः गम्यमानयोः एव सम्प्रसारणं, नार्थः नान्यत्। एतद् अर्थद्वयं च अत्र नास्ति इति। अत्र मूर्ति इत्यनेन किम् अस्ति महोदय तस्य केन? अर्थः द्रवमूर्ति इति उक्तं किल आ, मूर्ति इत्युक्ते द्रवस्य कः काठिन्यम्। ओ एवम् अस्तु पश्यन्तु, अत्र मूर्तिस्पर्शयो स्पर्शस्य अप्रतीतेः न सम्प्रसारणम्। न तन्तु न भवत्येव, नाम तद् स्पर्शस्य अप्रतीतिः अस्ति अत्र, स्पर्शप्रतीतिः नास्ति। किञ्च तत्र द्रवमूर्तिप्रसङ्गः तु नास्ति एव। वृश्चिक यथा घृतमेव पूर्वं द्रवः आसीत्, पश्चात् हार्ड् जातः, तादृशः अपि प्रसङ्गः नास्ति। अतः गतसूत्रेण सम्प्रसारणं प्रकृते न भवति इति अस्तु अस्तु अयमस्ति विषयः। तर्हि अस्तु, अद्य एतावान् विषयः पर्याप्तः, अथवा अग्रिमं सूत्रं पठनीयम्?
अग्रिमकक्षायां पठामि। अस्तु मान्य तर्हि मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरार्दिवन्तोऽष्टूयमानोऽप्यपुनो विवृजयते पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य एकाशीतितमः एषः पाठः अस्माकं क्रमसम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः शुभं सारोग्यं च भवतु भवतां दिनम् इति शुभं कामये नमः।